अथ श्री शिवस्तोत्रम्। देवा ऊचुः। देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्कर सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते दशेशाय शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विसङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय परमाय व्ययाय च। दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो। वयं ते शरणापन्ना सर्वथा परमेश्वर। सितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयम प्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां साङ्ख्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर। त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्म देवदेव नमोऽस्तु ते। देवा ऊचुः। देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्कर सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते दशेशाय शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विसङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय। परमायाव्ययाय च दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो वयं ते शरणापन्ना सर्वथा परमेश्वर। सितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयमप्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां शाङ्ख्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्म देवदेव नमोऽस्तु ते। देवा ऊचुः देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्करः सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते त्रिदशेशाय शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विषङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय परमाया व्ययाय च। दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो वयं ते शरणापन्ना सर्वथा परमेश्वर। सितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयमप्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां शाङ्ख्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्म देवदेव नमोऽस्तु ते। देवा ऊचुः देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्कर सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते त्रिदशेशाय शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विषङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय परमाय व्ययाय च। दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो वयं ते शरणापन्ना सर्वथा परमेश्वर। सितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयमप्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां शाङ्ख्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्म देवदेव नमोऽस्तु ते। देवा ऊचुः देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्कर सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते त्रिदशेशाय। शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विषङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय परमाय व्ययाय च। दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो। वयं ते शरणापन्ना सर्वथा परमेश्वर। शितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयमप्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां साङ्ख्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर। त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्मदेव देव नमोऽस्तु ते। देवा ऊचुः देवदेव महादेव भक्तानां भयप्रद नमो नमस्ते बहुशः कृपाकर महेश्वर। अद्भुता ते महादेव महालीला सुखप्रदा सर्वेषां शङ्करः सदां दीनबन्धो महाप्रभो। एवं मूढधियश्चाज्ञः पूजायां ते सनातनम् आवाहनं न जानीमो गतिं नैव प्रबुद्भुताम्। गङ्गासलिलधाराय ह्याधाराय गुणात्मने नमस्ते त्रिदशेशाय शङ्कराय नमो नमः। वृषाङ्काय महेशाय गणानां पतये नमः। सर्वेश्वराय देवाय त्रिलोकपतये नमः। संहर्ते जगतां नाथ सर्वेषां ते नमो नमः। भर्ते कर्ते च देवेश त्रिगुणेशाय शाश्वते। विषङ्गाय परेशाय शिवाय परमात्मने निष्प्रपञ्चाय शुद्धाय परमाय व्ययाय च। दण्डहस्ताय कालाय पाशहस्ताय ते नमः। वेदमन्त्रप्रधानाय सतजिह्वाय ते नमः। भूतं भव्यं भविष्यं च स्थावरं जङ्गमं च यत् तव देहात् समुत्पन्नं सर्वथा परमेश्वर। पाहि नः सर्वदा स्वामिन् प्रसीद भगवन् प्रभो। वयं ते शरणापन्ना सर्वथा परमेश्वर। शितिकण्ठाय रुद्राय स्वाहाकाराय ते नमः। अरूपाय स्वरूपाय विश्वरूपाय ते नमः। शिवाय नीलकण्ठाय चिताभस्माङ्गधारिणे नित्यं नीलशिखण्डाय श्रीकण्ठाय नमो नमः। सर्वप्रणतदेहाय संयमप्रणताय च महादेवाय सर्वाय सर्वार्चितपदाय च। त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां शाङ्क्यः पुरुष उच्यसे। पर्वतानां सुमेरुस्त्वं नक्षत्राणां च चन्द्रमा ऋषीणां च वसिष्ठस्त्वं देवानां वासवस्तथा। अकारः सर्ववेदानां त्राता भव महेश्वर त्वं च लोकहितार्थाय भूतानि परिषिञ्चसि। महेश्वर महाभाग शुभाशुभनिरीक्षक आप्यायास्मान् हि देवेश कर्तिन्वै वचनं तव। रूपकोटिसहस्रेषु रूपकोटिशतेषु ते अन्तं गन्तुं न शक्तः स्मदेव देव नमोऽस्तु ते।